നമസ്തേ പ്രിയ പ്രേക്ഷകാः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। सौदी राष्ट्रे विदेश औद्योगिकमेखलायां प्रवर्तमानानां कर्मकराणां विषये पूर्वं स्थापितः इखाम करः स्थगितुं सौदी सर्वकारः निश्चिगाय। सौदी भरणाधिकारी सल्मान राजकुमारः एव मन्त्रिसभामण्डलयोगे इत्थं न्यवेदयत्। इखाम करः नवीकर्तुं प्रतिवर्षं 600-900 सौदी रियाल रूप्यकाणि एकं कर्मकरं प्रति इखाम कररूपेण औद्योगिकसङ्घेन दातव्यम् अस्ति। नवनियमस्य प्राबल्ये निर्माणमेखलाः उत्पादनस्थानानि प्रभृतिषु कर्म कुर्वतां कर्मकराणां करं विना इखाम नवीकर्तुं शक्यते। 8.4 ലക്ഷം कर्मकरेभ्यः अस्य प्रयोजनं लभन्ते। सल्मान राजकुमारस्य विशाल हृदयं प्रति कर्मकराः धन्यवादं प्रकाशयन्ति। प्रिय प्रेक्षकाः, 27-द्विसहस्रतमवर्षे शास्त्रलोके अत्यन्तं कौतुकजनकं सूर्यग्रहणम् ऑगस्ट मासस्य द्वितीयदिने भविता। सूर्यस्य भूमेः च मध्ये चन्द्रे संक्रमिते अवसरे एव भागिकतया पूर्णतया तिरोधानप्रक्रिया भवति सूर्यग्रहणम्। ऑगस्ट मासस्य द्वितीये दिने सम्पूर्ण सूर्यग्रहणे लोकः साक्ष्यं भवेत्। शतवर्षाभ्यन्तरे एव ईदृश दैर्घ्यतमसूर्यग्रहणे लोकः साक्ष्यं भवेच्छ। 6 निमेषाः 23 त्रुटयश्च दैर्घ्ययुक्ते ग्रहणे चन्द्रः सूर्यं सम्पूर्णतया आच्छादयेत् इति अस्य प्रत्येकता। धन्यवादः।